सर्वसभायै नमः। ज्येष्ठेभ्यः अपाणिनीयप्रयोगाणां स्वरूपम् आन्तर्यञ्च इति मदीयः विषयः। अपाणिनीयप्रयोगः, अपाणिनीयशब्दाः, अपाणिनीयरूपाणि इत्येवं बहुधा प्रयोगाः श्रूयन्ते। किन्नाम अपाणिनीयम् इति आदौ किञ्चित् चिन्तनीयम्। किन्नाम अपाणिनीयम् इति प्रश्नस्य सामान्यम् उत्तरं तु उत्सूत्रम् अपाणिनीयम्। यत् विधायकसूत्रेण समर्थयितुं न शक्यते तद् अपाणिनीयम् इति सामान्यलक्षणम् अस्माभिः वक्तुं शक्यम्। अतः उत्सूत्रम् अपाणिनीयम् इति सामान्यलक्षणं वक्तुं शक्यम्। किन्तु तावन्मात्रम् अङ्गीकृतं चेत् एतेषु केषुचित् उदाहरणेषु विश्रामः, कापथः, दृढभक्तिः, शब्दानुशासनम्, उञ्चषष्ठः इत्यादीनि बहूनि उदाहरणानि उपलभ्यन्ते। एतेषु साधुता वक्तुं न शक्यते, यतः सूत्रैः, विधायकैः सूत्रैः वयं तानि समर्थयितुं न शक्नुमः। तत्रैव किञ्चित् अवधानीयताम्। एतेषामेव किञ्चित् स्पष्टीकरणार्थम् उदाहरणानि अत्र दर्शितानि। विश्रामः इत्यत्र नोदात्तोपदेशस्य इति सूत्रेण वृद्धिनिषेधः उक्तः। तस्मात् एतन्न भवति इति कारणतः, दीर्घः न भवति इति कारणतः तत् असाधुर्भवति। कापतः इत्यत्र पतः संख्याव्यादेः इति वार्तिकेन नपुंसकता उक्ता, किन्तु कापतः इति पुंसि प्रयोगः दृश्यते, तत्रापि असाधुता दृश्यते। दृढभक्ति इत्यत्र पूरणीय प्रियादिषु दृढशब्दः पठितः इति कारणतः अत्रापि उपोद्भावनिषेधः प्राप्तः। तस्मात् अत्रापि अपाणिनीयता इति वक्तुं शक्यते। शब्दानुशासनम् इत्यत्र समाननिषेधः उभयप्राप्तौ कर्मणि इति सूत्रेण, उञ्चषष्ठ इत्यत्र पूर्णगुणैः सूत्रेण समासनिषेधः। एवं सर्वेषु उदाहरणेषु अस्माकम् अपाणिनीयता इति भासते। किन्तु एते सर्वे प्रयोगाः वस्तुतः शिष्टैः प्रतिपादिताः, अतः साधुत्वम् एतेषाम् अङ्गीकरणीयमेव। एतेषु अपाणिनीयताम् आरोपयितुं वयं न शक्नुमः। अत्र विश्रामपदस्य एकस्य विषये साधुता कथं प्राचीनैः प्रतिपादिता इति एकम् उदाहरणं दर्शितम्। मिताम्रस्वः इति सूत्रे वाचित्वैरागे इति सूत्रात् वात शब्दस्य अनुवृत्तिम् अङ्गीकृत्य पुनः व्यवस्थितविभाषाञ्च आश्रित्य आचार्यैः तत्र समर्थनं कृतमस्ति। विश्रामादीनां समर्थनाय बह्व्यः युक्तयः दर्शिताः। अतः विश्रामादिशब्दाः अपाणिनीयाः इति न चिन्तनीयम् इति भाति। अत्र प्राचीनप्रयोगाः विभिन्नैः ग्रन्थकारैः समर्थिताः सन्ति। विशिष्य तत्त्वबोधिनी व्याख्यायां, बालमनोरमा व्याख्यायाम्, अन्येषु व्याख्याकारैरपि प्राचीनाः प्रयोगाः बहुधा समर्थिताः। मल्लिनाथादयः अपि प्राचीनान् प्रयोगान् बहून् समर्थयन्ति, येषु उत्सूत्रता इति सामान्यलक्षणं तन्न विधायकैः सूत्रैः समर्थयितुं न शक्यते। एवं समर्थनाय बह्व्यः युक्तयः ग्रन्थकारैः अथवा व्याख्याकारैः आदृताः। ते समर्थनप्रकाराः अत्र त्रिधा सङ्गृहीताः। क्वचित् समर्थनावसरे आर्षप्रयोगः, महाकविप्रयोगः इत्यादीन् शब्दान् प्रयुज्य ते प्रयोगाणां विषये स्वस्य असम्मतिं दर्शयन्ति। एतादृशप्रयोगः यथा यतन्ति, पीवरोरु इत्यादीनि अत्र उदाहरणानि। द्वितीयः क्रमः अस्ति स्थितस्य गतिः चिन्तनीया इति उद्देशेन ये प्रयोगाः प्राचीनैः कृताः तेषां विषये समर्थनयुक्तिः तैः प्रदर्श्यते। किन्तु तत्रापि व्याख्याकाराणां अथवा विवरणकाराणाम् असम्मतिरेव इति वक्तुं शक्यते। सीतायाः पतये नमः, कौसल्या सुप्रजा राम इत्यादीनि अत्र उदाहरणानि। तृतीयः क्रमः अस्ति विधायकसूत्रेण असिद्धे अपि सूत्रान्तरेण प्रकारान्तरेण वा
प्राचीनप्रयोगाः समर्थ्यन्ते। अयं तृतीयः प्रकारः। एतद् विषये एव नारायणभट्टतिरिः, यः भट्टोजीदीक्षितस्य काले आसीत्, एकत्र दीक्षितवर्येण सिद्धान्तकौमुदी रचिता। तस्मिन्नेव काले तेन प्रक्रियासर्वस्वग्रन्थः लिखितः। परस्परं मुखदर्शनं नासीत्। सिद्धान्तकौमुदी रचिता इति प्रक्रियासर्वस्वकारः जानाति वा न वा, मया तु न ज्ञायते। किन्तु प्रक्रियासर्वस्वग्रन्थः लिखितः इति भट्टोजीदीक्षितेन ज्ञातः आसीत्। तं द्रष्टुं सः केरलां प्रति गच्छति स्म। मध्ये मार्गं एषः भट्टतिरिवर्यः दिवङ्गतः इति वार्ता श्रुता, ततः प्रत्यागतः तेन इति कथा काचित् श्रूयते। एवञ्च समाने काले तत्र आसन्। अयं नारायणभट्टतिरिः विशिष्य एतादृशप्रयोगाणाम् अङ्गीकारविषये, विशिष्य विश्रामादिशब्दविषये सः बहुधा नैर्भर्यं दर्शयति। तावदेव न, भोजादीनां यद् मतमस्ति अथवा व्याकरणान्तराणि यानि सन्ति, पाणिनीयेतरव्याकरणानि यानि सन्ति, तैः उक्तमपि अङ्गीकरणीयमिति तस्य दृढतया प्रतिपादनमस्ति। श्लोकद्वयम् अत्र दर्शितमस्ति। दृष्ट्वा शास्त्रगणान् प्रयोगसहितान् प्रायेण दाक्षीसुतः प्रोचे तस्य तु विच्युतानि कथचित् कात्यायनः प्रोक्तवान्। तद्भ्रष्टा न्यवदत् पतञ्जलिमुनिः तेषां विनुक्तं क्वचित् लोकात् प्राक्तन शास्त्रतोऽपि जगदुः विज्ञाय भोजादयः पाणिन्युक्तं प्रमाणं न पुनरपरं चन्द्रभोजादिशास्त्रं केऽप्याहुस्तल्लगिष्ठं न खलु बहुविधाम् अस्ति निर्मूलशास्त्रं बह्वङ्गीकारभेदो भवति गुणवशात् पाणिनेः प्राक् कथं वा पूर्वोक्तिं पाणिनिश्चापि अनुवदति विरोधेऽपि कल्प्यो विकल्पः। आशयस्त एवं प्राचीनैः ऋषिभिः ये प्रयोगाः उक्ताः ते पाणिनिनापि अङ्गीकृताः। विशिष्य लोपशाकल्यस्य, अवङ्स्फोटायनस्य इति विभिन्नानां ऋषीणां मतम् उल्लिख्य पाणिनीयमते एवं लोपशाकल्यस्य इत्य शाकल्यस्य मते लोपः, तर्हि पाणिनीयमते किं, विकल्पेन लोपः इति तेन काचित् व्यवस्था कृता अस्ति। यत्र नामोल्लेखपूर्वकं मतम् उपस्थाप्यते तत्र विकल्पेन इति व्यवस्था अस्ति। तथैव पाणिन्यनन्तरं भोजादिभिः यदुक्तमस्ति तत्रापि विकल्पव्यवस्था अङ्गीकरणीया इति एतस्य कथनस्य सारः। अतः पाणिनीयसूत्रैः विधायकसूत्रैः अनुग्रहः न शक्यते, तत्र विकल्पव्यवस्था अङ्गीकरणीया इति एतस्य इदम्। अतः शिष्टप्रयोगाः ये सन्ति तत्रापि त्रयः प्रकाराः दर्शिताः। तेषु प्रकारेषु अन्तिमः प्रकारः यः अस्ति तस्य प्रकारस्य सर्वे प्रयोगाः अङ्गीकरणीयाः। तेषु अपाणनीयता न आरोपणीया, अपि तु उत्सूत्रत्वम् अस्ति चेदपि पाणिनीयत्वम् अङ्गीकरणीयम् इति सुबन्तेषु इति मम कथनस्य सारः। तिङन्तेषु विशिष्य धातुषु अहं किञ्चित् अन्यां दृष्टिम् उपस्थापयितुम् इच्छामि। तिङन्तस्थले वस्तुतः अपाणनीयता अस्ति किम् इति प्रश्नः मां बहुधा बाधते। इदानीं धातुषु पाणिनीयत्वम् अस्माभिः कथम् अङ्गीक्रियते? अद्य यः धातुपाठः उपलभ्यते तमवलम्ब्य पाणिनीया धातवः इत्युच्यन्ते। अद्य धातुपाठः कः अस्माभिः आधिक्येन आद्रियते? प्रायः सिद्धान्तकौमुद्याम् उक्ताः 2000 धातवः। सिद्धान्तकौमुद्यां धातुपाठः कुतः स्वीकृतः? ततः पूर्वं माधवीधातुवृत्तिकारः धातुपाठं परिष्कृतवान्, ततः ते स्वीक्रियन्ते। एवञ्च माधवीधातुवृत्तिकारः सिद्धान्तकौमुदीकारः अनयोः मतं 2000 धातवः इति अस्माभिः अङ्गीक्रियन्ते। ततः पूर्वं माधवीधातुवृत्तिकारः कुतः धातून् स्वीकृतवान् अथवा धातुपाठः तस्य मूलं किं, परिष्कारः कुतः कृतः? धातुप्रदीपः इति कश्चन ग्रन्थः आसीत्, तमवलम्ब्य सः कृतवान्। ततः पूर्वं धातुपाठस्वरूपं कीदृशमासीत्? क्षीरस्वामी इति कश्चन आसीत्। क्षीरस्वामिनः धातुपाठमधिकृत्य अयं धातुप्रदीपकारः धातून् परिष्कृतवान्। एवञ्च
क्षीरस्वामी धातु प्रदीपकारः माधवीयवृत्तिः सिद्धान्तकौमुदीकारः एते चत्वारः ग्रन्थाः पाणिनीयपरम्परायां धातुपाठविषये उपलभ्यन्ते। क्षीरस्वामिनः पूर्वं पाणिनीयधातुपाठः कथम् आसीत् इत्यत्र प्रमाणं किमपि न उपलभ्यते। यद्यपि वयं पाणिनीयधातुपाठः इति वदामः, वस्तुतः दीक्षितोक्तो वा अथवा माधवीयधातुवृत्तिकारेण उक्तः वा धातुपाठः पाणिनीयधातुपाठत्वेन उच्यते इति तु संग्रहः। पाणिनीयधातुपाठे 2000 धातवः सन्ति, किन्तु धातवः 2000 एव वा तथा चेत् न। यतः पाणिनीयधातुपाठे एव इत्यन्ये इति केचित् इति शब्दैः बहुधा प्रायः 300 धातून् तत्र उल्लिखन्ति। तस्मात् इत्यन्ये इति केचित् इति ये शब्दाः सन्ति, याः आनुपूर्वयः सन्ति, तेषां धातूनां का गतिः? ते पाणिनीयाः वा अपाणिनीयाः वा? सिद्धान्तकौमुद्यामेव उक्तत्वात् ते पाणिनीयाः। 2000 संख्याक धातुपाठे अनन्तर्भूतापि ते सन्ति एव। एवञ्च धातुपाठ भादिः सः अनुवर्तते, तन्नाम अनुक्तापि संग्रहणीया। दिवादिः तत्रापि अन्ये सन्ति, चुरादिः तत्रापि अन्ये सन्ति इति वचनं श्रूयते। तत्सर्वत्र किञ्चित् लिखितमस्ति। अतः एवं धातुपाठः सः दिवादिः अनुवर्तते, आकृते गणः इति एवं वदन्तः बहून् धातून् उल्लिखन्ति। तर्हि एते सर्वे पाणिनीयधातवः वा न वा? एतेपि पाणिनीयधातवः एव। तर्हि एतेषामपि पाणिनीयत्वम् अस्माभिः अङ्गीकरणीयं। तावदेव न, अग्रे गम्यताम्। एते कचन सन्ति। काशकृत्स्थधातुपाठः इति कश्चन धातुपाठः उपलभ्यते। अयं धातुपाठः पाणिनेः पूर्वम् आसीत् इति अङ्गीक्रियते। पाणिनेः पूर्वं विद्यमानः धातुपाठः अथवा व्याकरणग्रन्थः अयम् एक एव उपलभ्यमानः। अन्ये ग्रन्थाः प्रायः पाणिनेः पूर्वं ये ऋषयः आसन् तेषां तु ग्रन्थाः न उपलभ्यन्ते। अयं धातुपाठः उपलभ्यते। एतद्विषये काचित् विमतिरसि अस्ति। अयम् आधुनिको वा प्राचीनो वा इति। युधिष्ठिरमीमांसकः विशिष्य प्रतिपादयति अयं काशकृत्स्थधातुपाठः पाणिनेः पूर्वतनः इति। आधुनिकाः केचन पाणिनेः अनन्तरकालीनः धातुपाठः इति वदन्ति। यतः तस्य उपलब्धिस्तु कन्नडवृत्तियुक्ततया प्रकाशितः अस्ति, कन्नडलिप्या। सा वृत्तिः आधुनिकी इत्यत्र सन्देहः नास्ति। चन्नवीरकविः इति कश्चन वृत्तिं लिखितवान्, सा वृत्तिराधुनिकी, किन्तु धातुपाठः आधुनिकः न, पाणिनेः पूर्वं विद्यमानः इति बहुधा युधिष्ठिरमीमांसकः युक्त्या प्रतिपादयति। ममापि मतमस्ति पाणिनेः पूर्वं विद्यमानः अयं धातुपाठः स्यात् इति। अस्मिन् धातुपाठे 1800 धातवः पाणिनीयपाठे तन्नाम 2000 संख्यात्मके पाणिनीयधातुपाठे अविद्यमानाः तत्र उपलभ्यन्ते। तर्हि ते सर्वेपि अङ्गीकरणीयाः वा न वा? तेपि सर्वे अङ्गीकरणीयाः। कविकल्पद्रुमा इति कश्चन ग्रन्थः अस्ति, धातुपाठसम्बद्ध एव। तत्र 300 धातवः पाणिनीयधातुपाठे अनन्तर्भूताः तत्र उपसंगृह्यन्ते। एवं बहवः धातवः पाणिनीयधातुपाठे तन्नाम 2000 संख्यात्मके धातुपाठे अनुक्ताः धातवः बहवः सन्ति। एते सर्वे अस्माभिः अङ्गीकरणीयाः वा न वा इति कश्चन प्रश्नः भवति। अङ्गीकरणीय इत्यत्र द्वित्राः युक्तयः तत्र दर्शितः। यथा प्रसिद्धशब्दः विडम्बना, आडम्बरः इत्यादयः शब्दाः सन्ति। एतेषां मूलं किम्? एकन्तु कष्टेन काचित् व्युत्पत्ति दर्शनीया। वस्तुतः कोशकारैः डबि धातोः अवलम्बनं कृत्वा एतेषां विडम्बना इत्यादिषु डबि धातुः आदृतः अस्ति। अयं धातुः पाणिनीयधातुपाठे तन्नाम 2000 संख्यात्मके धातुपाठे अयं न प्रविष्टः। तर्हि विडम्बना, आडम्बरः इत्यादीन् शब्दान् वयं तिरस्कर्तुं शक्नुमः वा? न शक्नुमः। एतादृशाः शब्दाः अनन्ताः सन्ति। तत्रापि उणादिवृत्त्यादिषु दृष्टं चेत् बहून् धातून् सः पाणिनीयधातुपाठे अविद्यमानान् उल्लिखति। अतः धातुपाठक्षेत्रे
पाणिनीयधातवः अपाणिनीयधातवः इति विवेकः वस्तुतः न शक्यते। तत्रापि क्षीरस्वामी चुरादौ एकं श्लोकम् उदाहरति, प्रायः पूर्वमागतं वा न जानामि। धातुपाठे आगमभ्रंशादिकारणतः विवेक्तुं न शक्नुमः, किं त्यक्तव्यं किं न स्वीकरणीयमिति विषये महान् क्लेशः अस्ति इति क्षीरस्वामिनः वचनमस्ति। वस्तुतः पाणिनीयताविषयेपि धातुपाठविषये अयं विवेकः, किं त्यक्तव्यं किं स्वीकरणीयमित्यत्र मोहः महतामपि अस्ति। तस्मात् मम तु वर्तते पाणिनीयधातुपाठे सर्वेपि अत्र पाठे ते चागमभ्रंशात् महतामपि मोहतः न विद्मः किन्नु जहिमः किं वा तत्राद्महे वयम् इति क्षीरस्वामिनः वचनमेतत्। अतः धातुपाठे समग्रे धातुपाठे तत्र त्यक्तव्याः धातवः न सन्ति, अपि तु सर्वेपि धातवः अस्माभिः पाणिनीयसम्मतत्वेनैव स्वीकरणीयाः भवन्ति। उदाहरणं डबिधातोः एकमुक्तं। पाणिनीयेतर धातूनाम् अङ्गीकारात् प्रयोजनानि द्वित्राणि सङ्गृहीतानि। एकः डुण्डिराजः, प्रायः महाराष्ट्रादिषु तस्य महती ख्यातिरस्ति, गणपतेः नामान्तरम्। अयं डुडि धातुः, डुडि अन्वेषणे इति काशकृष्णः एतस्य धातोः उल्लेखं करोति। तस्मात् डुण्डिराजस्य साधुत्वं ततः एव वक्तव्यं भवति, मार्गान्तरं नास्ति। तिमशब्दविषये वयं तु पाणिनीयास्तु प्रशोदरादित्वम् उक्त्वा पुनः वर्णविपर्यय इति बहुधा सर्कस् कुर्मः, किन्तु तथा आवश्यकता नास्ति इति सिः हिंसागत्योः इति काशकृष्णधातुं पठति। तं धातुम् अवलम्ब्य प्रशोदरादित्वं विनापि वयं साधुत्वं वक्तुं शक्नुमः। महान् क्लेशः तत्र अनुष्ठातव्यः नास्ति सिंहशब्दात्। एवं वदमानः वसमानः इत्यादि प्रयोगाः महाभारतादिषु रामायणादिषु प्रयोगाः ये दृश्यन्ते ते सर्वेपि साधयितुं शक्याः अन्येषां धातुपाठानां धातूनाम् अङ्गीकारात्। एवञ्च वदधातोः वसधातोः उभयपदित्वं द्वित्रः, कातन्त्रः कातन्त्रव्याकरणे, शाकटायनं व्याकरणे, काशकृष्णव्याकरणे च उभयपदित्वम् अङ्गीकृतमस्ति। अन्यथा एते सर्वे आर्षप्रयोगाः इति अस्माभिः वक्तव्याः स्युः। तथा आवश्यकता नास्ति। एतेषां धातुपाठानाम् अङ्गीकारात् अस्माकम् इष्टसिद्धिर्भवितुमर्हति। एवं पृथिवी इत्यत्रापि पाणिनीयपरम्परायाम् अस्माकं क्लेशः अस्ति। तत्र कथं साधुत्वं वक्तव्यम् इति सम्प्रसारणम् उक्त्वा पुनः शीर्षासनं कृत्वा साधुत्वम् उच्यते, किन्तु काशकृष्णः तत्र पृथगातुम् अङ्गीकरोति। तस्मात् पृथिवी इत्यस्य रूपं क्लेशं विना साधयितुं शक्यः अस्ति। अतः एतादृशानि कानिचन प्रयोजनानि अन्येषां धातुपाठानाम् अङ्गीकारात् अस्ति इति कारणतः मम तु मतमस्ति, सर्वेपि धातवः पाणिनिना उक्ताः अनुक्ताश्च सर्वेपि धातवः ते अङ्गीकरणीयाः एव। ते अस्माकं पाणिनीयपरम्परायामेव अन्तर्भूताः सन्ति। अतः तत्र अपाणनीयता इति धातुक्षेत्रे नास्ति इति मतो वर्तते। अतः सूत्राणां साक्षात् अन्वयमात्रेण एव यदि चिन्तयेम तर्हि शिष्टप्रयोगाणां बहूनाम् असाधुता वक्तव्या भवेत्। विशिष्य अनन्ताः शब्दाः सन्ति येषां धातुमूलत्वं दर्श्यते, तत्र पाणिनीयपरम्परायां ते धातवः न दृश्यन्ते। अतः एतद् गुणः अनये भवेत्। अतः विशालां दृष्टिम् अवलम्ब्य अस्माभिः साधुतानिर्णयाय प्रयासः विधेयः इति उक्त्वा विरम्यते। विस्तरात् सर्वेभ्यो धन्यवादः।